श्रीमहामृत्युञ्जय कवचम् भैरव उवाच शृणुस्व परमेशानि कवचम् मनमुखोदितम् महामृत्युञ्जयस्यास्य न देयम् परमाद्भुतम् त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी यम् धृत्वा य पठित्वा च यम् श्रुत्वा कवचोत्तमम् तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जय कवचस्य श्रीभैरव ऋषिः गायत्री छन्दः श्रीमृत्युञ्जय रुद्रो देवता ॐ बीजां जूं शक्तिः सह कीलकं ह्रौं इति तत्त्वं चतुर्वर्गफलसाधने पाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाले विचित्रिते तत्रस्थं चिन्तयेत् साध्यां मृत्युं प्राप्नोति जीवते। ॐ जूं सह ह्रौं शिरः पातु देवो मृत्युञ्जयो मम श्रीशिवो वै ललाटं च ॐ ह्रौं भ्रुवो सदा शिवः नीलकण्ठो वतान्नेत्रे कपर्दीमेव तात्स्मृति त्रिलोचनो वतां गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभ्री दोष्टौ मेऽङ्कृत्तिकाम्बरः हनुं मे हाटकेशानो मुखं बटुकभैरवः कन्धरं कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवदनः पार्श्वौ मे मारशासनः शर्वं पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दूरो मेऽन्धकघातकः जागरुको वताज्जानु जङ्घे मे कालभैरवः गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं सद्यो जातु ममावतु रक्षाहीनं नामहीनं वपुः पातमृतैश्वरः ॐ पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्ममः ऐशान्यामीश्वरः पाया दाग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वं बलप्रमथनः पाताले परमेश्वरः दक्षदिशु दास पातु महामृत्युञ्जयश्च मां रणे राजकुलेद्यूते विषमे प्राणसंशये पायादोजुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मान्महोदयः सर्वदा सर्वतः पातु ॐ जूं सह ह्रौं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितां पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं य इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकास्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत् जपं कृत्वा गहे देवी सम्प्राप्स्यति सुखं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् ॐ श्रीमहामृत्युञ्जय कवचम् श्रीमहामृत्युञ्जय देवचरणार्पणमस्तु। ॐ श्रीमहामृत्युञ्जयाय नमः।